ईशानाम् जगतोऽस्य वेङ्कटपतेर्विष्णोः पराम् प्रेयसीम् तद्वक्षस्थलनित्यवासरसिकाम् तक्षान्तिसंवर्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगाम् पद्मासनस्थाम् श्रियम् वात्सल्यादिगुणोज्ज्वलाम् भगवतीम् वन्दे जगन्मातरम् ईशानाम् जगतोऽस्य वेङ्कटपतेर्विष्णोः पराम् प्रेयसीम् तद्वक्षस्थलनित्यवासरसिकाम् तक्षान्तिसंवर्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगाम् पद्मासनस्थाम् श्रियम् वात्सल्यादिगुणोज्ज्वलाम् भगवतीम् वन्दे जगन्मातरम् श्रीमन्कृपाजलनिधे कृतसर्वलोक सर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशीलसुलभाश्रितपारिजात श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये आनूपुरार्पितसुजातसुगन्धिपुष्पसौरभ्यसौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये सद्यो विकासितमुदित्वरसान्द्ररागसौरभ्यनिर्भरसरोरुहसाम्यवार्ताम् सम्यक्षु साहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये रेखामयध्वजसुधाकलशातपत्रवज्राङ्कुशाम्बुरुहकल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वचिह्नैः श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये ताम्रोदरद्युतिपराजितपद्मरागौ बाह्यैर्महोभिरभिभूतमहेन्द्रनीलौ उद्यन्नखांशुभिरुदस्तशशाङ्कभासौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये सप्रेमभीतिकमलाकरपल्लवाभ्याम् संवाहनेऽपि सपदिक्लममादधानौ कान्ताववाङ्मनसगोचरसौ कुमार्यौ श्रीवेङ्कटेशचरणौ शरणम् प्रपद्ये लक्ष्मीमहीतद गुरु परमात्मा परेषु गुरु परमात्मा परेषु आन्द्रमालाधरं शङ्खं चक्राब्जायुधधारिणं श्रीनरसिंहं महावीरं नमामीर्णमुक्तये आश्चर्यमेतदभिवीक्षितु कामयेशः राज्ञा सहैव निरगप्रथितप्रभावः क्षेत्रं च कूटमतिसुन्दरमापसद्यः श्रीनारसिंह जगतः कुरु सुप्रभातम् सज्जन साधु पूಜೆಯ ವೇಳೆಗೆ ಮಜ್ಜಿಗೆಯೊಳಗಿನ ಬೆಣ್ಣೆಯಂತೆ ಭಾಗ್ಯದ ಲಕ್ಷ್ಮೀ ಬಾರಮ್ಮ प्रपद्ये पार्थाय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिहतौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये मन्मूर्धिकाळियफणे विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनाम् चित्तेऽप्यनन्यमनसां सममाहितौ ते
श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये अम्लानहृष्यदवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दिताखिलमनोनयनौ तवैतौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये।